अस्माकं भगिनी कुसुमावती द्वारा लिखितं तथा दिग्दर्शितं कृष्णसुदामा मेलनम् इति नाटकं छात्राः सादरीकुर्वन्ति। संस्कृतमध्ये भवति कृष्णसुदामा मेलनं नाटकं प्रथमवारं संस्कृतमध्ये भवति। अतः अग्रिमं सूत्रं कुसुम भगिनीं समर्पयामि। धन्यवाद भगिनी। क्या कर लेगा प्रारब्ध बुरा, जब मुश्किल में ना साहस छूटा। उपवन हो या हो दुखी मन, फूलों सा बस हंसना सीखा। ऐसे ही सुदामा का परिवार ने दारिद्र्य में भी अपना हौसला बनाए रखा। देखिए तो, सूखी रोटी मिलने पर भी क्या उत्सव मन रहा है सुदामा के संसार में। शीघ्रमागच्छतु सुदामा संतान मंडली शीघ्रमागच्छतु। एवं भाषते यत् अद्य भिक्षां प्राप्तवती, चलतु स्वाति अद्य तु किञ्चित् खादितुं प्राप्नोति। चलन्तु सर्वे चलन्तु। शुभ समाचारम् ते सप्त रोटिका मिलिता। एतावती दीर्घा बालमण्डली, किन्तु रोटिका केवलं सप्त। पुत्री स्वाति एतत् तु गणितशास्त्रस्य विषयः अस्ति। प्रथमं तु बुभुक्षितमुदरम् उपरितः गणितशास्त्रज्ञः पिताश्री एतावत् कष्टं मा ददातु। शास्त्रान् त्यक्त्वा किं भवान् अद्य बालानां कृते पर्याप्त भोजन व्यवस्था कर्तुं न शक्नोति। अहं तु ब्राह्मणः, मम विषय ज्ञान साधना व्यवस्था तु वणिग विषयः अस्ति। भवता सह वाद विवादे अहं तु विजया भवितुं न शक्नोमि। पिता बुभुक्षा अस्ति। मामपि। माता मह्यं रोटिकां ददातु। समुद्रं पश्यतु, मरुस्थले कलिङ्गं जायते। तत्तु पिताश्री मां यदा कृष्णस्य कथां श्रवयति तदा भासते यत् सर्वं मातरः मां लड्डुकानि खादयन्ति। स्वामिन्, अहं तु भवता कृष्णस्य कथां श्रुत्वा उदरं पूर्णं करोमि, किन्तु एतेषां बालानां बुभुक्षां द्रष्टुं न शक्नोमि। अरे एतावती दीर्घा अश्रूणि। स्वामिन्, किं भवान् मां रोदनस्य अनुमतिम् अपि न ददाति। कृष्ण सर्वदा वदति यत् विपत्तिषु सर्वे मिलित्वा हसन्तु, धैर्य भवति, साहस भग्नं न भवति। स्वामिन्, भवान् सर्वदा वदति यत् सन्दीपनी आश्रमे अहं कृष्णस्य प्रियतम मित्रम् आस्म। सत्यमेव उक्तवान्, कथं पुष्टम्। एकवारं तस्मात् सहायतां याचयतु। न वसुन्धरे, एतत् उचितं नास्ति। अनुस्मृतु स्वामिन्, तस्मिन् सायंकाले सन्दीपनी आश्रमे एतावत् आर्द्राणि आसन् यत् यदि कृष्णः साहसं न अदृश्यत् तर्हि गुरुमातुः चुल्लिकां कथं प्रज्वलत्। तत्तु सत्यम्। तिमिरवने काष्ठ संग्रहण समय कृष्ण उक्तवान् न, उदरस्य कृते किमपि स्वबालानां कृते कृष्णस्य समीपं गच्छतु। अद्य तु भवती मम गृहं निष्कासयति एव। एवं मा वदतु स्वामी, एतत्तु मित्रेण सह मेलनस्य अवसरः अस्ति।
किन्तु रिक्तहस्ते मित्रेण सह मेलितुं कथं गमिष्यामि? कृष्ण पुत्रकं बहु रोचते किम्? मह्यम् अपि मातु। त्वम् अत्रैव तिष्ठ, अहम् आगच्छामि। दण्डराजन् प्रवासे मया सह चलतु। पश्य स्वामी, कृष्णस्य नाम्ना तु प्रतिवेशिनी अपि यत् सरलतया पृथुकानि ददवती। स्वामिन्, एतत् निर्गच्छामि, एतत् स्वीकरोतु। किञ्चित् अहं खादितुं शक्नोमि वा? श्रवण, त्वम् आगच्छ, वयं पश्यामः यत् सप्तरोटिकानां विभाजनं कथं कुर्मः। अहं गच्छामि द्वारिकानगरे। ऐसे ही सुदामा के परिवार ने दारिद्र्य में भी अपना हौसला बनाया हुआ था। पत्नी की बात मानकर सुदामा निकल तो पड़े, लेकिन मन में आते विचारों के उतार चढ़ाव और कृष्ण की बातें कभी वृक्ष से, कभी समुद्र से, तो कभी पुष्प से और कभी अपने दंडराज से कहते हुए मित्र कृष्ण की सुवर्ण नगरी द्वारका की ओर चल पड़े सुदामा। बहु दूरमस्ति वा? एषा ध्वनिः कुतः आयाति? हे कृष्ण कृष्ण। कदा आरभ्य राजन् राजन् इति वदति, तथा च भयमपि करोति। दण्डराजन्, अरे राजन् इति उक्तेव तदे एव जीवा मुखे जीवा आगता। सम्भाषणं तु कृष्णेनैव पाठितमास्म। यदा काष्ठः कृष्णस्य ओष्ठं स्पर्शं करोति तदा सः वेणुः भवति। वेणु भवतुं काष्ठमपि स्वहृदये छिद्रं कारितवती। तर्हि तु करोतु, एतव्य छिद्रव्य इव मधुरस्वरा निर्गच्छन्ति, तदा सा गोकुलवासिनः मग्ना भवन्ति। कृष्ण स्ववेणु तु गोकुलेव त्यक्तवान्। शृणु दण्डराजन्, भवान् तस्य प्रतुकस्य पोटलीमुत्सारयतु। अहो भाग्यं सुदामा। तपः कियत् उग्रम् अस्ति। किंचित समय स्थित्वा विश्रामं कृत्वा गच्छतु। भवतः ध्वनिं किम् अभवत् दण्डराजन्? भवान् तु एतावत् अधीरं भूत्वा चलति यत् मम ध्यानं तु प्रतुके एव अस्ति। अहं किमपि नावदत्। अरे सुदामा, भयं मास्तु, उपरि पश्यतु। अहं तु अभंग कदम रक्षस्मि, कृष्णस्य मम स्मरणं कारयतु। कदम वृक्षः आभागा कथं भवितुमर्हति? कृष्णः ग्वाले सह तु कदम वृक्षस्य एव उपरि आरोह्य तु गोपिकानां घटानां भग्नति स्म। एतत् एव चिन्तयामि यत् यमुना तीरे अभविष्यं चेत् कृष्णस्य बाल्यकालम् अपक्षयम् अदृश्यम्। गुरुकुले अपि कृष्ण गोकुलस्य वार्तां कृतं भावेन प्रहरति स्म। चेत् कृष्ण इदानीं गोपिकाभिः तथा च ग्वालैः सह मिलति, किमर्थं न? कुतः ध्वनिः आयाति? अरे वामतः पश्यतु, अहं स एव समुद्रः यस्मिन् द्वारिकानगर्याः प्रतिबिम्बः दृश्यते। कियत् मधुरं जलं समुद्रे विलयं भवति, तथापि समुद्रस्य जलं क्षारीयम् एव भवति। भवत्यतः एतत् प्रश्नम् उचितम् अस्ति। याः नद्यः मयि विलयं भवन्ति ताः नद्यः कृष्णवियोगेन पीडिता यमुनायाः तथा च गोकुलवासिनां कथां श्रावयति। गोकुले कृष्णस्य हृदयः अस्ति,
किन्तु कृष्ण स्वर्गस्य पुरतः कर्तव्यं न विस्मर्तुमिच्छति। अहं तु मम तरङ्गानाम् उपरि गर्वं करोमि स्म, किन्तु अद्य ज्ञातवान् यत् भावना प्रवाहानां प्रलयात् भगवान् अपि भयते। यः मम इव भारी न भवेत् तस्मै प्रलयस्य का भीतिः। प्रलयस्य वार्तां मा करोतु दण्डराजन्, कृष्णेन सह मेलनस्य समयागच्छति। मम हृदयस्पन्दनस्य गतिः तु एवमेव वर्धन भवति। सुदामा भ्राता, कृष्णः भवतः सह यदि मिलेत चेत् माम् अपि सूचयतु। मित्रमस्ति मम, अवश्यमेव मेलिष्यति। सुदामा, एष समुद्रे वा भवान् मने संशयात्पनं करोति। एतानि कङ्कटानि रामा शान्ता जाता वा? एतावत् सोढुं न शक्नोति किम्? दण्डराजन् पश्यतु, पुरतः एव द्वारिका नगरी आगता। इदानीं सुदामा कृष्णेन सह मेलितुं कङ्कटानि अपि अवरुद्धयितुं न शक्नोति। भगवान्, अन्यः स्थाने यदि मह्यं नेत्रं ददाति चेत् अहमपि अद्भुत द्वारिका नगरीं द्रष्टुं भविष्यम्। यदि भवतः समीपे वाणी न अभिविष्यति चेत् एतावती दीर्घा यात्रा कथं पूर्णा अभवत्। कितनी सुंदर बात कही दंडराज ने कि अपना अहंकार छोड़कर भारहीन रहो तो प्रलय का क्या डर। अपने विश्वास और प्रेम के सहारे सुदामा कृष्ण के दरबार पे तो पहुंच गए, लेकिन ये द्वारपाल अरे रे तिष्ठा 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 कुत्र गच्छति? मम मित्रेण सह मेलितुम्। एतत् द्वारिकाधीशः कृष्णस्य भवनम् अस्ति। भवान् भ्रमेण अत्र आगतवान्। पूर्णतः सम्यक् स्थानम् आगतवान्। कृष्ण एव मम मित्रमस्ति। उच्च उष्णीय तापमानस्य कारणात् एतस्य मनस्थितिः काचित् असन्तुलिता जाता। अरे गच्छन्तः पोरबन्दरतः पादाभ्याम् आगतवान्। अत्र कृष्णेन सह मेलने विना तु न गमिष्यामि। अद्य अक्षय तृतीया। अद्य अक्षय तृतीया। सावसरे यथा गंगा धरं शीतलं कर्तुम् अवतरितवती, तथैव एषा भिक्षुका समित्रेण मेलुताम् आगतवान्। अरे पश्य पश्य, तस्य पादयोः कियत् कङ्कटानि सन्ति, तथा च एकम् एकवस्त्र सः धृतवान्। तत् अपि स्वेदयुक्तमस्ति। कृष्णस्य मित्राणि तु राजवेशभूषा धारयित्वान् रथेन आगच्छति। एकवारं कृष्णं सन्देशं ददातु यत् भवतः मित्र सुदामा आगतवान्। भवान् अनर्गलं वार्ता कृत्वा अस्माकं समयं नष्ट करोति। भ्राता, एषा ब्राह्मण अस्ति। राज्ञादेशानुसारेण वयं ब्राह्मण अवरुद्धं हितुं न शक्नुमः। एष तु सत्यमेव उन्मादः अस्ति। भवान् महाराजानं पृच्छतु। द्वारिकाधीशस्य जय। पोरबन्दरतः कश्चित् ब्राह्मण आगतवान्। किन्तु अस्मिन् विषये चिन्ता किमर्थम्?
स भवत्याः मित्रम् अस्ति एव वदति। मित्रं तस्य नाम किम् अस्ति? नाम तु सुदामा कथितवान्। सुदामा, सुदामा, मित्र सुदामा। रुक्मिणी भगिनी एतादृशः कः आगतवान्? द्वारकाधीशः स्वमेव उत्थाय तस्य स्वागताय झटिति प्रस्थितवान्। सत्यभामे सुदामा कृष्णस्य गुरुकुलस्य मित्रम् आसीत्। किन्तु एतादृशः एतादृशः अधीरः अहमपि प्रथमवारं पश्यामि। अरे भगिनी पश्यतु, स्वेदयुक्ता तस्य वस्त्रं, तथापि सः आलिङ्गनं करोति। राजा अस्ति, एतदपि स्मरणं नास्ति। मैत्री प्रेम मध्ये धनिकता निर्धनतः कः पश्यति? रुक्मिणी पश्यतु, कः आगतवान्? मम मित्रः सुदामा आगतवान्। आम् स्वामी। सः एतस्मात् दूरात् आगतवान्। तस्य पादप्रक्षालनस्य व्यवस्थां तु कारयतु। महाराज, रुक्मिणी भगिनी भवतः रुचिकर भोजनस्य निर्माणं कारयितवती। अवश्यमेव सत्यभामे, किन्तु पूर्वं मम मित्रस्य शान्तता काचित् न्यूना भवेत्। मम शान्तता तु त्वं दृष्ट्वा एव समाप्ता जाता कृष्ण। तिष्ठं भूत्वा किं पश्यति? पादप्रक्षालनं कारयतु। न महाराज्ञी, एतत् सौभाग्यं तु कस्मै अपि न दास्यामि। अहं स्वयं मम हस्ताभ्यां पादप्रक्षालनं करिष्यामि। सुदामा, आसनं, मित्रम् आसनं स्वीकरोतु। किन्तु महाराज, पदयात्रां कृत्वा मम तु साक्षात् भगवान् मिलति। अरे भगवान् अपि भोगम् इच्छति। वदतु सुदामा, मम कृते किम् आनीतवान्? अरे किमपि न अहम् आनेतुं शक्नोमि। भवान् अवश्यमेव किमपि उपगोहं करोति। कृष्ण, किमपि न मम समीपे कुत किमपि नास्ति। मम भातृजाया रिक्तहस्तेन त्वां प्रेषितुं न शक्नोमि। अरे तद्दण्डस्य उपरि किम् अस्ति? सुदामा, अरे तत् तु मार्गे। अरे भवान् इदानीं पर्यन्तं स्मृतिः अस्ति यत् मह्यं पृथुकम् अतीव रोचते। अरे एकाकी एव किं खादिष्यति? मित्रं भोजनं न कारयिष्यति किम्? द्वौ घ्रासौ पृथकं खादनेन जिह्वा तु संतृप्ता जाता सुदामा, किन्तु मनः बुभुक्षितः एव अभवत्। किञ्चित् भागतुम् अस्माकम् अस्ति महाराज। मित्रं चलतु। मनसः तृप्ति मम भाग्ये नास्ति। गोकुले मित्राणां कृत्वा एतावत् कृत्वा कुत्र तृप्ता भवति स्म। गुरुमातु पुत्रस्य कृते तु भावेन लोककम्पनं कारितवान्। एतत् कथा तु न अशुनवम्। रुक्मिणी, गुरुकुलस्य तु समयः किम् अद्भुतः। गुरुमातुः हस्ताभ्यां भोजनस्य तु स्वादमेव अनुभवम् आसीत्। वार्तालापेषु मम भोजनं स्वादहीन अभवत्। न महारानी, भोजनं तु बहु स्वादिष्टम् अस्ति। ब्राह्मणस्य पूर्णां भवेत्, एतत् एव पर्याप्तम्। अरे मित्रम्, एतत् किम्?
रुक्मिणी मिष्टान्नं मधुराणि आनयतु। निश्चयेन भोजने मृच्छिका अधिकः अभवत्। एतद् अर्थम् एव एतस्य नेत्राभ्याम् अश्रुधारा प्रवहति। अरे मित्र, किमपि न, केवलं भवतां स्नेहं दृष्ट्वा मम भावपूर्णम् अभवत्। स्मरणमस्ति वा, यदा वने काष्ठछेदनार्थं गच्छामः तदा दूरात् एव सर्प दृष्ट्वा सुधामा त्वं कियत् बिभेषि स्म? मां तु इदानीम् अपि भयमस्ति। तथा च अद्य एतावत् दूरात् मित्रेण सह मेलितुम् आगतवान्। एतावत् प्रेमः स्वल्पमस्ति वा? अहं कुत्र एकाकी, अस्माकं मित्र तव साहसं सर्वदा मया सह अस्ति। अरे भवन्तु शान्तिपूर्णेन कक्षे वार्तालापं कृताम्। चलतु मित्रम्। कृष्ण, अहं श्रुतवान् यत् सुदामा आगतवान्। तौ भ्रातः, किन्तु भवान् तं पुनः गदा चालयितुं न पाठयेत्। एतत् अर्थं स विवेति। आं ब्राह्मण, तु वेदां पठेत्, तत एव पर्याप्तम्। आम्, सुदामा, कृष्ण अपि श्लोकोच्चारण सम्यक् रूपेण पुनः पाठयतु। मम श्लोकान् श्रुत्वा तु एषा शयनं करोति स्म। आम्, भवतः गायनमपि मधुरम् आसीत्। चलतु श्वः पुनः प्रातः ब्रह्मार्थ मिलामः। सुदामा, इदानीम् अहं भवता काष्ठभारं न उत्थापयिष्यामि। त्व उपरि तु संसारस्य भारमस्ति, मम काष्ठं भारतु यत् कठिनं नास्ति। सर्वान् स्वभागानां भारवहनं करणीयं मित्रम्। अधिका रात्रि जाता स्वामी, भवान् अपि शयनं करोतु। न महाराज्ञी, मम मित्र उत्थितवान् चेत् स्वम् एकाकी ज्ञात्वा विचलितः भविष्यति। भवतः एतेन मित्रप्रेमणा अहं योगिनी अभवत् स्वामी। संसाराय मित्र, पत्नी, प्रेमी, राजा तथा च अत मित्रस्य तस्य भवान् दर्शितवान्। तस्य स्वरूपस्य वर्णनं शब्दाः एव न्यूनाः भविष्यन्ति। भवती शयनं करोतु। अद्य मम मनः सान्दीपनी गुरुकुलतः बहिः आगन्तुं न इच्छति। आं स्वामी। अरे कथं शयनं कृतवान्? कृष्ण, कृष्ण कुत्र अस्ति? अत्रैव अस्मि मित्रम्। केवलं बाल्यकालस्य दुःखाचपि स्मरणम् आगतम्। पूर्वाहं गोमितुं न शक्नोमि, तथा च अद्य तु नेत्रमिलाम्यां करोमि। पूर्वतः सदा कृष्ण। भवतः सह समयस्य तु सज्ञानम् एव भवति। इदानीम् अहं गमिष्यामि। सुदामा, अग्रिमवारं पृथकं रुक्मिण्याः कृते अपि आनयतु। भगिनी, एतादृश किम् आसीत्? सत्यभामा, किंचित प्रतीक्षा करोतु। सुदामा प्रथम गृहे प्राप्येत्। सबके मन में यही संशय कि पोहे में ऐसा था क्या? सुदामा के प्रेम में घोला हुआ कृष्ण का उपकार, मित्रता का स्वाद। अब तक तो मित्र प्रेम में भावान्वित हो
सुदामा की सब परेशानियां भूली हुई थी, लेकिन जैसे ही कदम सुदामा के परिवार की तरफ, संसार की तरफ उठने लगे, तब फिर से उनके मन की चिंता दंडराज समझने लगे। अरे इदानीं पादो किमर्थं शने जातो? अहं कृष्णं मम वेदानाम् उक्तवान् एव न शक्नोत्। अहं भवतं कतिवारं सङ्केतं कृतवान्। इदानीं स्वपत्नीं बालकां च किम् उत्तरं दास्यामि? ते कियत् आशारताः सन्ति। सज्जतां करोतु। कस्य दण्डराज? राजकीय भोजन इदानीं कटुशब्दे पाचनं भविष्यति। कुटः शब्द तु सोढुं शक्नोमि दण्डराज, किन्तु यदा भार्या अश्रु प्रहर्वति तदा श्रीकृष्ण श्रीकृष्ण त्राहि माम्। नेत्रोद्घाटयतु सुदामा, कुत्र आगतवन्तः स्म? अरे दण्डराज, ग्रामं तु अत्रैव अस्ति अस्माकं, कुत्र गतम्? अरे पुत्रान् आगच्छतु, दृष्ट्वा चिन्तनम् एव करिष्यति किम्? अरे वसुन्धरा, अश्विन, स्वाति, सर्वे कुत्र गता? पिताश्री आगतवान्, पिताश्री। अरे एषा राजकुमारः पिताश्री तव वदति। स्वामिन् भवान् आगतवान्, पश्यतु अस्माकं भवनम्, अस्माकं वस्त्राणि। अरे एतेषु वस्त्रेषु तु अहं भवन्तं न अभिजानामि, एतत् सर्वं किमस्ति कथम्? एषा भवतः कृष्णस्य लीला अस्ति। सुदामा नगर्या सुदामा वर्षं स्वागतमस्ति। रामानगरी? सर्वे वदन्ति यत् सुदामा वर्यस्य कृपया एव ग्रामे समृद्धि आगता। अहं किमपि न। अरे एतावन्ति दीर्घानि अश्रूणि यदा रोदनस्य दिवसा आसन् तदा हसति स्म, किन्तु इदानीं यदा हसनस्य दिवसा आगता तदा। पिताश्री, भवनं तु पश्यतु, तत्र कुत्र गच्छति? कुत्र गच्छति? मां भावने निद्रां कथमागमिष्यति? मम जीवनम् इदानीं साधना तथा च कृष्णः समर्पिता भविष्यति। रुक्मिणी ने कहा था ना, प्रभु आपका तो हर स्वरूप उदाहरण है संसार के लिए, कभी पुत्र, कभी पत्नी, तो कभी प्रेमी, और आज मित्रता के इस स्वरूप के तो सब भक्त हो गए। अरे कहाँ गए सब? कहीं कृष्ण युग में तो नहीं पहुंच गए? आइए सब और हमारे सभी कलाकारों से मिलिए और उनका हौसला बढ़ाइए। सबसे पहले सुदामा और परिवार। सुदामा, राजीव, मुंबई। मम भार्या वसुंधरा सृष्टि सिंह रांचीतः। अश्विन परिचयं ददातु। सुदामा पुत्र अश्विन आदर सिंह रांची। दादा परिचयं ददातु। सुदामा पुत्र श्रवण अर्चिका बनर्जी रांची। भगिनी परिचय ददाति। सुदामा पुत्री स्वाति ओमी शिखा। और दंडराज अपराजिता सिंह। अरे कदम वृक्ष त्वमपि परिचय ददातु। मां अहं कदम वृक्ष अस्मि। मम नाम गीता वर्मा। अहं समुद्र अस्मि।
मम नाम अनुपमा भिंडर, देहली। द्वारपाल द्वारपालीशस्य द्वारपाल कविता नागपुरतः। द्वारपाल भ्राता परिचय ददातु। द्वारपाल गीता पवार, मुंबई पनवेल। द्वारिका नरेश। सुदामस्य मित्र कृष्णा, साईलता, सत्यभामा, कृपया परिचय ददातु। कृष्णा पत्नी सत्यभामा शिक्षागुप्ता परिचय ददातु। कृष्ण पत्नी रुक्मिणी, रेश्मा शिंदे, मुंबई। ताऊ बलराम, कृपया परिचय ददातु। गदाधारी बलराम यमीश। बहुत सुंदर। और मैं इसके लिए चेतन महोदय और संजय महोदय का भी बहुत बहुत धन्यवाद करूंगी। उनकी सहायता के बगैर ये संभव नहीं था। बहुत सुंदरम, अति सुंदरम, मनमोहनक। बहु उत्तमं, बहु सम्यक् नाटिका।